अमरकोशः नामलिङ्गानुशासनं प्रथमं काण्डम् अहनाट्यवर्गः निषादर्शपदान्दारषड्जमध्यमदैवताः पञ्चमश्चेत्यमी सप्ततन्त्रीकण्ठोत्थिताः स्वराः काकलितुकले सूक्ष्मे ध्वनौ मधुरा स्फुटे कलोऽन्तस्तु गम्भीरे तारोत्तिच्छैस्त्रयस्त्रिषु नामरचमध्यस्थो द्वाविंशतिविधोध्वनिः समन्द्रः कण्ठमध्यस्थस्तारशिरसि गीयते समन्वितलयस्वेकतालो वीणातु वल्लकी विपञ्ची सातन्त्रीभिः सप्तभिः परिवादिनी ततो ततं वीणादिकं वाद्यमानद्धम्मुरजादिकं वंशादिकं तु सुशिरं कांस्यं तालादिकं घनं ततद्विधमिदं वाद्यमादित्रोतोद्यनामकं मृदङ्गामरजाभेदास्मङ्ग्यालिङ्ग्योद्भुताश्रयः स्यादिषट्पटहोढः कावेरी स्त्रीनन्दभिः पुमान् आनकः श्री स्यात् कोनो वीणादिवाननं वीणादण्डप्रवालः स्यात् कुवस्तु प्रसेवकः अवलम्बकस्तु गायोऽस्यावपराहो निबन्धनम् वाद्यप्रभेदानमरुमड्डुरिण्डिमजज्झराः मर्दलः पणवोऽन्ये च नर्तकीलासिके समे विलम्बितं धृतं मध्यं तत्त्वमोघो खणं क्रमात् तालः कालक्रियामाणं लयस्यापि मथा श्रियाम् पुनरेकवारं वदति वा? ततं वीणादिकं वाद्यमानम् प्रारम्भतः निषादर्शखगान्धारषड्जमध्यमदैवताः पञ्चमश्चेद्यमी सप्ततन्त्रीकण्ठोत्थिताः स्वराः काकलितु कले सूक्ष्मे मनोमुद्रा स्फुटे मनोमन्दस्तम्भीरे तारोचिच्छैस्तेषु नृणामुरसिमध्यस्थोद्भाविंशतिविधोध्वनिः समन्द्रः कण्ठमध्यस्थस्तारशिरसि गीयते समन्वितलयस्ते कथालो वीणातु वल्लकी विभन्ति सा पुतन्त्रीभिः सप्तभिः परिवादिनी तदं वीणादिकं वाद्यमानद्धं रजादिकं पुंसादिकं सुशिरं कांस्यं तालादिकं गणं चतुर्विधमिदं वाद्यं वादित्रातोज्ञामकं मृदङ्गामृजाभेदाः सङ्ख्यालिङ्ग्योऽर्थकाश्रयः स्यादिशः पटकोशः कावेरी श्रीहुन्दुभिः पुमान् आनकः पटकोश्री स्यात् कोनो वीणादिवादनं वीणादण्डप्रवालः स्यात् रूपस्तु प्रसेवकः कोलम्बकस्तु कायोऽस्यापणाहो निबन्धनं वाद्यप्रभेदाडवमड्डुरिण्डिमजज्जलाः मर्दलः पणवोऽन्ये नर्तकीलासिके समे विलम्बितं धृतं मध्यं तत्त्वमोघो घनं क्रमात् कालकालक्रियामाणं रेसां यथा स्त्रियाम् कथा अस्ति वा? अस्ति चिर अस्तु समापयतु। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः। अस्तु।